पंचदशं संभाषणं देहलीन गमिष्यामः विरामसमये कुत्रापि प्रवासं करिष्यामः आगामी सप्ताहे मम कार्यालयतः पंचजनाः नवदेहलीन गमिष्यन्ति इति श्रूयते वयमपि तैः सह गमिष्यामः देहल्याम् कुत्र वासम् करिष्यामः ते सर्वेऽपि धर्मशालायाम् वासम् करिष्यन्ति भोजनम् उपाहारमन्दिरे करिष्यामः तात श्वः आरभ्य मासम् यावत् विरामः अस्ति वयमपि प्रवासार्थं गमिष्यामः भविष्यति चिन्ता मास्तु पुत्रौ उष्णजलम् पास्यतः तत् कथं नेष्यामः अपि भविष्यति तत् खाद्यानि वयम् प्रथमम् एव क्रेष्यामः देहल्याम् अतिशैत्यम् अतः अधिकानि वस्त्राणि स्वीकरोतु तत्र गन्तुम् कः चीटिकाः क्रेष्यति

तथैव उपवेक्षावः